तं विशुद्धबोधविग्रहं समस्तदूषणाप नमामि इन्दिरापतिं सुखाकरं सतां गतिं भजेश शक्तिसानुजं शचीपतिप्रियानुजं सङ्घ्रिमूलये नरा भजन्ति हीनमत्सरः पतन्ति नो भवार्णवे वितर्कवीचि सङ्कुले विविक्तवासिनः सदा भजन्ति मुक्तये मुदा निरस्य इन्द्रियादिकं प्रयान्ति ते गतिं स्वगं तमेकमद्भुतं प्रभुं निरीहमीश्वरं विभुं जगद्गुरुं च शाश्वत तुरीयमेव केवलं भजामि भाववल्लभं कुयोगिनां सुदुर्लभं सभक्तकल्पपादपं समं सुसेव्यमन्वा अनूपरूपभूपतिं नतोऽहमुर्विजापतिं प्रसीद मे नमामि ते पदाब्ज भक्ति देहि मे। पठन्ति ये स्तवम् इदं नरादरेण ते पदं व्रजन्ति नात्र संशयं त्वदीय भक्ति संयुताः। ॐ राजाधिराजाय प्रभय्यसाहिने नमो वयं वैश्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वैश्रवणो ददातु। कुबेराय वैश्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोज्यं स्वाराज्यं वैराज्यं पारमेष्ठ्यं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्याये स्यात् सार्वभौमः सार्वायुषां दादात् परार्धात् पृथिव्यै समुद्रपर्यन्ताया एकराडिति तदप्येष श्लोको विगीतो मरुतः परिवेष्टारो मर्तस्यावसंगृहे आवीक्षितस्य कामप्रेर् विश्वे देवा सभासदेति। ॐ विश्वातश्चक्षुरोद विश्वातो मुख विश्वातो बाहुरुद विश्वातस्पात संभाव्यान्तमधि सम्पदत्रैर्द्याव भूमि जनयन् देव एकः। ॐ दाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ नमो भगवते उत्तमश्लोकाय नम आर्यलक्षणशीलव्रताय नमोपशिक्षितात्मनोपासितलोकाय नमः साधुवादनिकषणाय।